मान्य महोदय भवताम अस्मिन् वार्तावली कार्यक्रमे स्वागतं व्याहरामि। साधु। अहं ज्ञातमिह यत् भवतः काव्ययात्रा यत् त्रिवेणी कवित्वेन विख्याता वर्तते सा काव्ययात्रा कदा प्रारब्धा कथं च प्रारब्धा इति। एवमेवं साधु साधु भवता पृष्टं। वस्तुतः काव्यस्य अङ्कुरस्तु शैशवे एव समुद्भूतः। एवं दुर्भाग्यवशात् अहं पितृहीनः सञ्जातः, तर्हि पितृचरणानाम् अभावः एव तावत् कवितारूपतां दधे। मया हिन्दीभाषायां लिखितं यत् लघुशैशव में ही अनाथ बना, जनकाशित स्नेह हुआ सपना, फिर भी किस पूज्य पिता के लिए मन मेरा सदा ललचाया करे, किस प्रेयस का अनुराग सखे कवि मन की कविता बन जाया करे। रोमांच इयं कविता आसीत् यदा हम द्वादश कक्षायाः विद्यार्थी आसम्। एवं तस्मिन् काले हिंदी भाषायां लिखितम्। अनेनैव प्रकारेण सैव काव्यधारा संस्कृत भाषायाम् अपि समग्र। तावता कालेन संस्कृतस्य ज्ञानं तादृशं परिष्कृतं नासीत्। इलाहाबाद विश्वविद्यालये पठितुं समागतः बी ए कक्षायां, तदा मया छन्दशास्त्रम् अधीतम्। तत्र च गुरुजनानां सङ्गतिः सञ्जाता। यावदेव छन्दशास्त्रस्य ज्ञानं सञ्जातं तावदेव तावत् संस्कृतकाव्यधारा मदीया निरर्गलरीत्या अग्रेसरीभूता। एवं विश्वसाहित्यदृशा संस्कृतवाङ्मयं कथं विशिष्यते तत्र तद् ज्ञातुमिच्छा। साधु साधु अयमपि तावत् अतीवमहत्त्वपूर्णः प्रश्नः वर्तते। परन्तु अहं तावत् दृढतया इदं विश्वसिमि एवं यत् संस्कृतम् एव सर्वासां विश्वभाषाणां मूले क्वचिद् वर्तते। एवं सत्यं। रशनभाषायां यत् यः आयशर शब्दः वर्तते सोपि अश्वः एव वर्तते। अस्तु, अश्वतः एव। ग्रीक भाषायां डिडोमि क्रिया यत् या वर्तते सा ददामि क्रिया एव वर्तते, यतो उभयोः क्रियोः एकः एव समानार्थः। एवम् आङ्ग्लभाषायाः का कथा, आङ्ग्लभाषायां तु सर्वे एव शब्दाः संस्कृतमूलकाः। एवम् अत्र तावत् षष्टिः वर्तते तत्र षष्टिः वर्तते। एवम् अत्र तावत् नासा वर्तते तत्र तावत् नोज् वर्तते। एवम् अत्र तावत् अक्षि वर्तते तत्र तावत् आई वर्तते। एवम् अत्र तावत् मुखं वर्तते तत्र तावत् माउथ् वर्तते। एवम् अनेन प्रकारेण यावन्तोऽपि शब्दाः तत्र वर्तन्ते ते सर्वेपि शब्दाः संस्कृतमूलकाः। एवम् अत एव अहं विश्वसिमि यत् प्राचीनतमे काले समग्रेपि भूतले केवलं भारतीया संस्कृतिः एव आसीत्। एवम् अस्याः तावत् प्रमाणानि सर्वत्र वर्तन्ते। एवम् सुमेरुसंस्कृते संस्कृतौ अन्य तत्र तावत् मिश्रदेशस्य संस्कृतौ संस्कृतस्य अनन्ताः शब्दाः तत्र वर्तन्ते। अत एव संस्कृतं सर्वविश्वभाषामूलम् इति मदीया मतिः। अभिराजवर्य, सकलेपि विश्वे विशालतमेस्मिन् भारतवर्षे तत्रापि सामञ्जस्य विधानदृशा संस्कृतवाङ्मयस्य स्थानं कीदृशं विलोकयति भवान्? यत् संस्कृतम् एव वस्तुतः भारतं वर्तते, तो हि ग्रामेषु नगरेषु च समानतया संस्कृतस्यैव प्रभुत्वं वर्तते। संस्कृतभाषायाः रूपेण यद्वा गुजराती पञ्जाबी बङ्गाली भाषायाः रूपेण सत्यं केवलं शरीरस्य परिवर्तनं वर्तते, अन्यथा समानाः एव शब्दाः। संस्कृतस्य शब्दाः यदा गुजराती भाषायां प्रयुज्यन्ते तदा तेषाम् अर्थपरिवर्तनं न जायते। एवं सत्यं। यः अभिप्रायः स एव तत्र यदा वृक्षः रुक्षो भवति पञ्जाबी भाषायां तदापि तावत् वृक्षः एव तस्य अर्थः भवति। एवम् अनेन प्रकारेण राज्यभाषायाः गर्वः अभिमानस्तु सर्वथा वृथा एव। एवं वस्तुतः अभिमानस्तु संस्कृतस्य एव अस्माभिः करणीयः। अत एव निखिलभारते या इदानीम् एकता राष्ट्रिया एकता दृश्यते तस्याः एकतायाः कारणं राजनीतिः न वर्तते, तस्याः एकतायाः कारणं केवलं संस्कृतं, यतोहि निखिलमपि भारतं वेदम् एव स्वकीयं ग्रन्थं मन्यते, पुराणम् एव स्वकीयं धर्मग्रन्थं मन्यते। सत्यं। तो संस्कृतम् एव इदानीं बध्नाति भारतं, बध्नाति कथं बध्नाति, कथं बध्नाति? सप्त पवित्र पर्वत माध्यमेन, सप्त पवित्र नदी माध्यमेन, सप्त मोक्षदा पुरी माध्यमेन। एवम् एवम् एवम्। तर्हि संस्कृतम् एव राष्ट्रियैकतायाः मूलम्
इत्यहं तावत् स्वीकरोमि। एवं भवान् आधुनिक साहित्य रचनायां तत्रापि गलज्जलिका प्रणयने गीतिका प्रणयने आधुनिक गीतिकासु विशेषतः विख्यातः। वयं किमपि भवद्भिः रचितं गलज्जलिका उत वा गीतं श्रोतुकामः। साधु साधु साधु। वस्तुतः प्रियवर, यदा मया संस्कृतभाषया काव्यरचना प्रारब्धा, मम अयं प्रतिज्ञा आसीत् यत् तादृशीं संस्कृतकविताम् अहं रचयिष्यामि या संस्कृतकविता हिन्दी काव्यापेक्षया अपि तावत् अतीव सरला भविष्यति। तर्हि एकां तावत् लघ्वीं गीतिं श्रावयामि। इयं गीतिः वर्तते, शोभते नहि राका शशिना विना, शोभते नहि राका शशिना विना, मोदते नहि राका शशिना विना, वनिकायां फुल्लन्ति सुमानि, वनिकायां फुल्लन्ति सुमानि, माधुरी न गृहीता यलिना विना, माधुरी न गृहीता यलिना विना, शोभते नहि राका शशिना विना।